अथ 26 सर्गः। तद्वचः सत्यमक्लीबम् सारणेनाभिभाषितम् निशम्य रावणो राजा प्रत्यभाषत सारणम्। यदि मामभियुञ्जीरन् देवगन्धर्वदानवाः नैव सीतामहम् दद्याम् सर्वलोकभयादपि। त्वम् तु सौम्य परित्रस्तो हरिभिः पीडितो भृशम् प्रतिप्रदानमद्यैव सीतायाः साधु मन्यसे। को हि नाम सपत्नो माम् समरे जेतुमर्हति। इत्युक्त्वा परुषम् वाक्यम् रावणो राक्षसाधिपः आरुरोह ततः श्रीमान् प्रासादम् हिमपाण्डुरम्। बहुतालसमुत्सेधम् रावणोऽथ दिदृक्षया ताभ्याम् चराभ्याम् सहितो रावणः क्रोधमूर्च्छितः। पश्यमानः समुद्रम् तम् पर्वतांश्च वनानि च ददर्श पृथिवीदेशम् सुसम्पूर्णम् प्लवङ्गमैः। तदपारमसह्यम् च वानराणाम् महाबलम् आलोक्य रावणो राजा परिपप्रच्छ सारणम्। येषाम् के वानरा मुख्याः के शूराः के महाबलाः के पूर्वमभिवर्तन्ते महोत्साहाः समन्ततः। केषाम् शृणोति सुग्रीवः के वा यूथपयूथपाः। सारणाचक्ष्व मे सर्वम् किम् प्रभावाः प्लवङ्गमाः। सारणो राक्षसेन्द्रस्य वचनम् परिपृच्छतः आबभाषेऽथ मुख्यज्ञो मुख्यांस्तत्र वनौकसः। एष योऽभिमुखो लङ्काम् नर्दंस्तिष्ठति वानरः। यूथपानाम् सहस्राणाम् शतेन परिवारितः। यस्य घोषेण महता सप्राकारा सतोरणा लङ्का प्रतिहता सर्वा सशैलवनकानना। सर्वशाखा मृगेन्द्रस्य सुग्रीवस्य महात्मनः बलाग्रे तिष्ठते वीरो नीलो नामैष यूथपः। बाहू प्रगृह्य यः पद्भ्याम् महीम् गच्छति वीर्यवान् लङ्कामभिमुखः कोपादभीक्ष्णम् च विजृम्भते। गिरिशृङ्गप्रतीकाशः पद्मकिञ्जल्कसन्निभः स्फोटयत्यतिसंरब्धो लाङ्गूलम् च पुनः पुनः। यस्य लाङ्गूलशब्देन स्वनन्ति प्रदिशो दश एष वानरराजेन सुग्रीवेणाभिषेचितः। युवराजोऽङ्गदो नाम त्वामाह्वयति संयुगे वालिनः सदृशः पुत्रः सुग्रीवस्य सदा प्रियः। राघवार्थे पराक्रान्तः शक्रार्थे वरुणो यथा एतस्य सामतिः सर्वा यद्दृष्टा जनकात्मजा। हनूमता वेगवता राघवस्य हितैषिणा बहूनि वानरेन्द्राणामेष यूथानि वीर्यवान्। परिगृह्याभियाति त्वाम् स्वेनानीकेन मर्दितुम् अनुवालिसुतस्यापि बलेन महता वृतः। वीरस्तिष्ठति सङ्ग्रामे सेतुहेतुरयम् नलः। ये तु विष्टभ्यगात्राणि क्ष्वेडयन्ति नदन्ति च उत्थाय च विजृम्भन्ते क्रोधेन हरिपुङ्गवाः। एते दुष्प्रसहा घोराश्चण्डाश्चण्डपराक्रमाः 800 दशकोटिशतानि च य एनमनुगच्छन्ति वीराश्चन्दनवासिनः। एषैवाशंसते लङ्काम् स्वेनानीकेन मर्दितुम्। श्वेतो रजतसङ्काशश्चपलो भीमविक्रमः बुद्धिमान् वानरः शूरस्त्रिषु लोकेषु विश्रुतः। तूर्णम् सुग्रीवमागम्य पुनर्गच्छति वानरः विभजन् वानरीम् सेनामणीकानि प्रहर्षयन्। यः पुरा गोमतीतीरे रम्यम् पर्येति पर्वतम् नाम्ना संरोचनो नाम नानानगयुतो गिरिः। तत्र राज्यम् प्रशास्त्येष कुमुदो नाम यूथपः। योऽसौ 100 सहर्षम् परिकर्षति। यस्य बाला बहुव्यामा दीर्घलाङ्गूलमाश्रिताः ताम्राः पीताः सिताः श्वेताः प्रकीर्णा घोरदर्शनाः। अदीनो वानरश्चण्डः सङ्ग्राममभिकाङ्क्षति। एषोऽप्याशंसते लङ्काम् स्वेनानीकेन मर्दितुम्। यस्त्वेष सिंहसङ्काशः कपिलो दीर्घकेसरः
निभृतः प्रेक्षते लङ्काम् दिधक्षन्निव चक्षुषा विन्ध्यम् कृष्णगिरिम् सह्यम् पर्वतम् च सुदर्शनम् राजन् सततमध्यास्ते सरम्भो नाम यूथपः 100 30 हरिपुङ्गवाः यम् यान्तम् वानराघोराश्चण्डाश्चण्डपराक्रमाः परिवार्यानुगच्छन्ति लङ्काम् मर्दितुमोजसा यस्तु कर्णौ विवृणुते जृम्भते च पुनः पुनः न तु संविजते मृत्योर्न च सेनाम् प्रधावति प्रकम्पते च रोषेण तिर्यक् च पुनरीक्षते पश्यलाङ्गूलविक्षेपम् क्ष्वेणत्येष महाबलः महाजवो वीतभयो रम्यम् साल्वेयपर्वतम् राजन् सततमध्यास्ते शरभो नाम यूथपः एतस्य बलिनः सर्वे विहारा नाम यूथपाः राजन् 140 तथैव च यस्तु मेघ इवाकाशम् महानावृत्य तिष्ठति मध्ये वानरवीराणाम् सुराणामिव वासवः भेरीणामिव सन्नादो यस्यैष श्रूयते महान् घोषः शाखा मृगेन्द्राणाम् सङ्ग्राममभिकाङ्क्षताम् एष पर्वतमध्यास्ते पारियात्रमनुत्तमम् युद्धे दुष्प्रसहो नित्यम् पनसो नाम यूथपः एनम् 100 शतार्धम् पर्युपासते यूथपायूथपः श्रेष्ठम् येषाम् यूथानि भागशः यस्तु भीमाम् प्रवल्गन्तीम् चमून् तिष्ठति शोभयन् स्थिताम् तीरे समुद्रस्य द्वितीय इव सागरः एष दर्दुरसङ्काशो विनतो नाम यूथपः पिबंश्चरति यो वेणाम् नदीनामुत्तमाम् नदीम् 60 बलमस्य प्लवङ्गमाः त्वामाह्वयति युद्धाय क्रोधनो नाम वानरः विक्रान्ता बलवन्तश्च यथा यूथानि भागशः यस्तु गैरिकवर्णाभम् वपुः पुष्यति वानरः अवमत्य सदा सर्वान् वानरान् बलदर्पितः गवयो नाम तेजस्वी त्वाम् क्रोधादभिवर्तते एनम् 170 पर्युपासते एषैवाशंसते लङ्काम् स्वेनानीकेन मर्दितुम् एते दुष्प्रसहा वीरा येषाम् सङ्ख्या न विद्यते यूथपायूथपः श्रेष्ठास्तेषाम् यूथानि भागशः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 26 सर्गः।